सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः पुनरेकवारं। कथं सन्ति सर्वे? कुशलम्। उत्तमम्। अस्तु, अत्र एतावत्पर्यन्तं 5 जनाः एव दृश्यन्ते। सरेमाग्रे प्रायः अन्ये अपि आगच्छेयुः। गृहपाठमपि किञ्चित् दत्तवान् अहं कृतं वा सर्वैः? आं महोदय, परन्तु अत्र एकः क्लेशः आसीत्। प्रथमश्लोके प्रथमभागे किञ्चित् क्लेशः अनुभूतवती। दर्शयितुं शक्नोति वा महोदय? न महोदय, अत्र न कृतवती, सङ्गणके न कृतवती महोदय। एतदेव तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं तदेव किल। प्रथमभागस्य क्लेशः तपस्वाध्यायनिरतं तदेव यदि स्वीकर्तुं शक्नुमः। तत्र लघु दीर्घ दीर्घ इति आवश्यकम्। अस्तु, तर्हि तत्र यथा नियमः तथा नास्ति इति वा? आम्, भवितुमर्हति, सर्वत्र भवत्येव इति न। ओ अस्तु वा? आमामां, तत्रापि अनुष्टुप्छन्दसः उपभेदाः अपि सन्ति। अत्र एव किल महोदय, अहमपि फेल् कृतवती। पास् फेल् वयं न कुर्मः, अस्माकं यावत् ज्ञानमस्ति तावत् परीक्षणम् एव कर्तुं शक्नुमः। भेदाः भवितुम् अर्हति इत्युक्ते भवान् किञ्चित् विस्तारेण वक्तुं शक्नोति? उपभेदाः, अनुष्टुप्छन्दः इति मुख्यप्रकारः, तस्यापि उपभेदाः सन्ति, यत्र च लघुगुरूणां क्रमः भिन्नः अस्ति। ओ अस्तु। प्रत्येकस्मिन् पादे अष्ट एव वर्णाः, किन्तु तेषां लघुगुरु इत्यानुगुणं रचना भिन्ना भवितुमर्हति। श्लोकः यः मया दर्शयितः पूर्वतनपाठे, स मुख्यश्लोकः। तस्मिन् श्लोके मुख्यनियमाः उक्ताः। अस्तु महोदय, अनन्तरं तत्र श्लोके एव संयुक्तादयं दीर्घं सानुस्वारं विसर्गसम्मिश्रणं विज्ञेयमक्षरं, तत् किम् अस्ति महोदय? विज्ञेयमक्षरं विज्ञेयम् इत्युक्ते ज्ञातव्यम्। ओके, अस्तु, वयं ज्ञातव्यम्। आम्, अवगन्तव्यम्। गुरु पदान्तस्थं विकल्पेन। ओ अस्तु, तदेव ज्ञातव्यम्। सत्यं सत्यम्। अस्तु अस्तु। तस्मिन् श्लोके कुत्र कुत्र गुरु भवितुम् अर्हति इत्यस्य विषये एव उक्तमस्ति। संयुक्ताद्यक्षरं, विसर्गसम्मिश्रम्, अनुस्वारसहितं, नो चेत् पदान्ते यत्किमपि यः कोऽपि अक्षरः भवतु तस्यापि विकल्पेन गुरु संज्ञा इति न गुरुत्वं वक्तुं शक्नुमः इत्येव। अन्ये सर्वे लघुः। यत् लघु इत्युक्ते अन्यत्र तु क्लेशः नास्ति। ह्रस्वः अस्ति चेत् लघुः, तावदेव। अन्यैः अपि कृतं वा गृहपाठरूपेण किञ्चित्? सरावः प्रथमपादे एव सामान्य प्रश्नः अस्ति, परन्तु द्वितीय तृतीय चतुर्थपाद सम्यक्। तथा वा? उत्तमम् उत्तमम्। अन्येषां किम् अवलोकनम्? महोदय, पदद्वयं कृतं। तत्रैव क्लेशः भवति। प्रथमपादे एव प्रकाशः भवति, तत् कारणात् चिन्तितवन्तः यदि सम्यक् अस्ति वा नास्ति।
अस्तु भ्रमजातः अस्तु अस्तु तर्हि अन्येषां श्लोकानामपि कुर्वन्तु तेन स्रावः भवति अस्तु तस्य विषये किञ्चित् अधिकं चिन्तनं चर्चा आवश्यकी वा नो चेत् अग्रे सरेम गृहपाठस्य प्रयोजनं तावदेव आसीत् यः श्लोकः अस्माभिः पठितः तस्य दृढीकरणं भवतु इत्येव न तु अस्माकं मुख्यविषयः छन्दः सरेम वा अग्रे अस्तु तर्हि अत्र अन्ये अग्रिमः श्लोकः गतकक्षायां वयं पठितवन्तः वा न पठितवन्तः तर्हि पठतु जेके महोदय एव पठतु कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः तर्हि एकवारं गायनम् इत्युक्ते कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः उत्तमम् अत्र पदच्छेदः अपि वदतु भवान् एव कोऽन्वस्मिन् कः अस्मिन् कः अस्मिन् मध्ये किं किं भवितुमर्हति कः कः न अस्मिन् एकनिमिषम् अत्र नूतनं वर्ड डॉक्युमेंट कॉपी पेस्ट कर्तुं शक्नुमः तावत् किमपि भवति कोऽपि दर्शितवती माम् अस्ति वा वाट्सएप मध्ये अस्ति वा वाट्सएप मध्ये अस्ति इदानीं चैट विंडो मध्ये स्थापयामि एकनिमिषं वाट्सएप मध्ये अस्ति चेत् अहं तत्र तस्मात् प्राप्तुं शक्नोमि वाट्सएप मध्ये कुत्र चैट मध्ये वा चैट विंडो मध्ये अस्ति एकनिमिषम् अत्र वा द्वितीयश्लोकः वा उत्तमं धन्यवादाः तर्हि वदतु इदानीं जेके महोदय कः न अस्मिन् कः न अस्मिन् साम्प्रतं एतावदेव पश्यतु एकवारं कः न अस्मिन् न मिलित्वा किं भवति नो न अकार अकार योजनेन न दीर्घ न सवर्ण दीर्घ सन्धि अत्र किमस्ति पदे साक्षात् तर्हि सामान्यतया एकवारं स्मारयामि यत्र कुत्र यदि वकारः यकारः अस्ति चेत् प्रायः यण् सन्धिः इति चिन्तयामः यण् सन्धिः भवति चेत् वकारः कस्य स्थाने आगच्छति एकः स्थाने यण् खलु तर्हि इकारस्य यकारः उकारस्य वकारः तर्हि अत्र कः नु अस्मिन् उत्तमम् तर्हि उकारः अस्ति चेत् तस्मात् तस्य स्थाने वकारः अनन्तरम् तस्मात् पूर्वं को इति अस्ति तर्हि अत्र मध्ये प्रायः किञ्चित् भवितुमर्हति वा एतादृशं लेखितव्यम् नो चेत् तत्र सन्धिः कथं कः इत्यस्य स्थाने को मध्ये अवसानं चिन्तयितुं शक्नुमः स्पष्टं वा सर्वेषां कृते प्रश्नः
स्पष्टः अस्ति वा प्रश्नः अस्ति वा प्रश्नः किञ्चित् नास्ति वक्तव्यं महोदय। हा अग्रे किमर्थम् अत्र अहम् अवसानं स्थापितवान् स्पष्टं वा अवग्रहचिह्नं तत्र अस्ति। न न न अवग्रहचिह्नं न विसर्ग भवितुम् ओ अत्र अकार तु नास्ति खलु साक्षात् अस्मिन् नु अस्ति तस्य नकारः विसर्गस्य स्थाने ओकारः क इत्यस्य ओकारः स्थाने आं महोदय विसर्गस्य अवग्रह स्थाने उकारः अनन्तरम् ओकारः आगच्छति। सत्यं मध्ये अवग्रहचिह्नं भवितुम् अर्हति वा न न न नास्ति। तर्हि कः नु अस्मिन् साम्प्रतम् अत्र किं भवति अस्मिन् साम्प्रतं केवलं वर्णमेलनं जातम् अत्र आम् हा अत्र कश्चन सन्धिः भवितुम् अर्हति वा अत्र नास्ति। न न पदान्ते नकारः अस्ति चेत् कः सन्धिः नश्व न अनुनासिक हा उत्तमम् उत्तमं गमनागमसन्धिः तत्र किम् उक्तमस्ति हा तर्हि कदा भवति सः सन्धिः पदात् हा अस्तु अस्माकम् अत्र पत्रिका अस्ति खलु लिङ्क् प्रेषयतु कोऽपि विद्यामहोदय अस्ति वा तत्र सञ्चिका सञ्चयनं सङ्कलनं कृतं खलु लिङ्क् अस्ति वा प्रेषितवती अपि PDF अस्ति अत्र वाट्साप् मध्ये इदानीं प्रेषयितुं शक्नोति वा वाट्साप् मध्ये तत्रैव द्रष्टुं शक्नुमः खलु पूर्वपदस्य अन्ते नकार णकार अस्ति चेत् another वर्ग will be added. नकारस्य स्थाने नकार नकार विसर्गसन्धिः एकनिमिषम् तर्हि अत्र तस्य प्रसक्तिः अस्ति वा नास्ति इत्येव मम प्रश्नः नास्ति प्रसक्तिः नास्ति हा किमर्थं नास्ति अत्र स्वरः नास्ति स्वरः नास्ति सारी अस्तु सर्वेषां कृते स्पष्टता वा उदाहरणार्थं किमस्ति उदाहरणं वदतु गमनागमसन्धेः उदाहरणं तस्मिन् इव किं भवति मिलित्वा तस्मिन् इव अत्र नकारस्य द्वित्वं भवति स्मरन्ति वा सर्वे परपदस्य प्रथमवर्णः स्वरः प्रथमपदस्य अन्तिमवर्णः न इत्येतेषु अन्यतमः तस्मात् पूर्वम् अकारः तस्मिन् प्रसङ्गे इत्यस्य द्वित्वं तावदेव निमित्तत्रयं तत्र अस्तु हा तर्हि अत्र अग्रे किं भवति जेके महोदय अस्मिन् साम्प्रतं लोके गुणवान् लोके गुणवान् कः च गुणवान् च वीर्यवान् तर्हि अत्र किं किम् अभवत् गुणवान् कः अत्रापि किमपि सन्धि कश्चन सन्धि भवति वा न भवति तदेव कारणं खलु कः च कश्च कथम् अभवत् गुणवान् वीर्यवान् वदतु
विसर्गस्य स्थाने सकारः आगतः कथं तकारः आरम्भे किम् आसीत् सकारः ससजुषोरुः तदनन्तरं विसर्जनीयस्य सः विसर्जनीयस्य सः खरि परे अत्र खरि खर् अस्ति परे। वा अस्ति न। खर् अस्ति खर् अस्ति खर् अस्ति अनन्तरं करवसानयोर्विसर्जनीयः विसर्जनीयः इत्यनेन विसर्जनीयः तस्य विसर्जनीयस्य सः उत्तमं तस्मात् सकारः आगतः सकारः अनन्तरं श्चुत्वसन्धि स्तोः श्चुनाश्चु शुः इति शुः अनन्तरं श्चुत्वसन्धि भूत्वा तत्र विसर्गस्य कश्चन सकारस्य स्थाने शकारः आगतः बहु उत्तमं तावदेव द्वितीयपादे जग्गे महोदय धर्मज्ञः च धर्मज्ञः च अत्र किम् अभवत् धर्मज्ञश्च समानं प्रक्रिया अनन्तरं कृतज्ञः च सत्यवाक्यः दृढव्रतः सत्यवाक्यः अत्र किम् अभवत् विसर्गसन्धि उकारः अनन्तरम् ओकारः कथं केन सूत्रेण विसर्गसन्धि सत्यं सत्यवाक्यस्य सत्यवाक्यो कथम् अभवत् दकार अस्ति चेत् व्यञ्जन अस्ति व्यञ्जनं तु अस्ति तर्हि एषः व्यञ्जनम् एतद् व्यञ्जनं कीदृशं हल् अस्ति तर्हि अतोरोरुप्लुतादप्लुते हलि च अतोरोरुप्लुतादप्लुते किं वदति परपदस्य प्रथमवर्णः अकारः नास्ति अश् भवतु हश् भवतु अश् अश् न तु हश् अश् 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 आम् अशि परे किं किम् अशि परे प्रथमपदस्य अन्ते रकारः सः रकारः रोः स्थाने आगतः इति अनन्तरं तत् रकारस्य पूर्वे अकारः भवति तत्रापि अस्ति यकारः पूर्वं यकारः अनन्तरम् अकारः अनन्तरं विसर्गः सत्यं तर्हि आहत्य कानि सूत्राणि प्रथमं तु ससजुषोरुः अनन्तरं तथैव अनन्तरं अतोरोरः प्लुतादप्लुते तत्रापि हलि च इत्यनेन नित्यं भवति नित्यम् आम् अश् नास्ति खलु अश् मध्ये अच् तथा हश् अपि हश् इत्यत्र हलि च इत्यनेन नित्यं भवति उकारत्वं तर्हि अ उ इत्यनेन मेलनेन ओकारः भवति किमर्थं केन सूत्रेण गुणसन्धिविधायकसूत्रं किम् गुणसन्धि सूत्रं सूत्रमस्ति आदेगुणः न अदेङ्गुणः गुणसन्धि आद्गुणः अचि पूर्वपरयोः एकः गुणः संहितायां बहु उत्तमं तर्हि आद्गुणः इत्येव सूत्रं तर्हि पूर्वपरयोः जातं तावत् अस्तु अनन्तरं दृढव्रतः इति पदच्छेदः इत्यस्य विषये कश्चन प्रश्नः नास्ति अस्तु तर्हि पदच्छेदस्य अनन्तरं किं कुर्मः पदपरिचयः तर्हि कानि पदानि अत्र शैलजा महोदय वदतु पदस्य अर्थः तथैव पदस्य विश्लेषणमपि करोतु कीदृशं पदमिति
प्रथमे पादे यानि पदानि सन्ति तेषामेव वदतु। अहं वा महोदय? आमामां भवती एव। इदानीं भवती एव। कः अस्मिन् साम्प्रतं न न न लोके पदपरिचयः, प्रत्येकस्य पदस्य विश्लेषणं। कः कीदृशं पदम्? अकारान्तपुल्लिङ्ग प्रश्न पदं प्रथमा पुरुषः प्रथमा विभक्ति एकवचनं। तस्य प्रातिपदिकं किं? किं प्रातिपदिकं? किं शब्दस्य सर्वनामशब्दस्य किं शब्दस्य सर्वनामशब्दस्य पुल्लिङ्गे प्रथमा विभक्ति एकवचनान्तपदं कः? बहु उत्तमं। तर्हि सर्वैः अवगतं वा? किम् इति सर्वनामपदं, किं शब्दस्य कीदृशं सर्वनामपदम् इति सर्वनामशब्दः? मकारान्तसर्वनामशब्दः। मकारान्तसर्वनामशब्दस्य पुल्लिङ्ग प्रथमा विभक्ति एकवचनान्तं रूपम्। उत्तमम्। अग्रे नु इति? नु इति अव्ययपदम्। अस्मिन् इति अस्मिन् सर्वनामपदस्य एव, किन्तु इदम् सर्वनामपदस्य एतत् पदस्य एव नास्ति, तत्पदस्य तत्पदस्य किं भवति? तस्मिन् भवति। इदम् इत्यस्य सर्वनामपदस्य सप्तमी विभक्ति एकवचनान्त पुल्लिङ्गपदम्। उत्तमम्। अग्रे साम्प्रतं अव्ययपदम्। अव्ययं तस्य अर्थः अस्ति वर्तमानकाले इति। साम्प्रतम् इत्युक्ते इदानीम्, अधुना, सम्प्रति एव। साम्प्रतम्। अग्रे प्रथमपदम् अत्रैव। एकनिमिषं। प्रथमपादे तु एतानि एव। अग्रे युवि महोदय वदतु। लोके अकारान्त नपुंसकलिङ्ग सप्तमी एकवचन पुल्लिङ्ग महोदय। लोकः इति। लोकः। तर्हि अकारान्त पुल्लिङ्ग सप्तमी एकवचन। बहु उत्तमम्। अग्रे गुणवत् तकारान्त प्रातिपदिकं प्रथमा विभक्ति एकवचन लिङ्गः पुल्लिङ्ग। उत्तमम्। अग्रे कः पूर्ववत् एव। किं पूर्ववत्? किं वदतु सर्वम्। आम्। किं सर्वनाम शब्द मकारान्त पुल्लिङ्ग प्रथमा एकवचन। बहु उत्तमं। च अव्ययम् इति वक्तव्यम्। अव्ययं च वीर्यवान् वीर्यवत् प्रातिपदिकं। बहु उत्तमं। पुल्लिङ्ग तकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचन। बहु उत्तमं, बहु उत्तमं। विद्या महोदय अग्रे। महोदय वीर्यवान् दर्भज्ञः अकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्ति एकवचनं। समस्तपदमपि अस्ति। समस्तम् एतत् पदं। न धर्मज्ञ इत्यत्र समस्तपदमस्ति एतत्। यथा गुणवान् वीर्यवान्
इति समस्तपदं नास्ति। धर्मज्ञ इत्यत्र सुबन्तानां योजनेन एतस्य पदस्य व्युत्पत्तिः। ओ ओ अस्तु अस्तु। हा, अत्र किं भवति, कश्चन प्रत्ययः आगच्छति, अत्र पदद्वयं नास्ति, समस्तपदं नास्ति। कुत्र समस्तपदं कुत्र न इत्यस्य अभ्यासेन एव स्पष्टता भवति। यत्र धर्मज्ञः अत्र धर्मज्ञ इत्येतेषां समस्तपदम्। धर्मः अनन्तरं ज्ञः वा? तत्तु अनन्तरं द्रक्ष्यामः, किन्तु इदानीं किं वक्तव्यम्, अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं समस्तपदं। ओ समस्तपदं तावदेव। शक्यं चेत् च इति च इति अव्ययपदम्। आम्, कृतज्ञः तदपि समस्तपदम्, अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनम्। उत्तमम्। यः च अव्ययपदं, सत्यवाक्यः अकारान्त पुल्लिङ्ग, तत्रापि समस्तपदम् अस्ति वा महोदय? सत्यवाक्यः अस्तु। अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं समस्तपदम्। उत्तमम्। दृढव्रतः तत्रापि समस्तपदम्, अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। बहु उत्तमम्, उत्तमम्। तर्हि अग्रे स्मिता महोदय तस्य अन्वयः करोतु। अन्वयः इत्युक्ते आकाङ्क्षा वा महोदय? आकाङ्क्षा तस्मात् पूर्वं वा, एकनिमिषम्, अस्माभिः किं किं कृतमस्ति। आकाङ्क्षा अन्वयस्य पूर्वं कृतवन्तः वा वयम्? एकनिमिषम्। पद आकाङ्क्षा, सत्यं। तर्हि आकाङ्क्षा इत्यत्र आरम्भं प्रथमे किं, प्रथमसोपानं किम् आकाङ्क्षायां? क्रियापदं किम् इति। क्रियापदम् अस्ति इति भवति वा? अस्ति भवति इति चिन्तयतु। आम्, क्रियापदम् अस्ति। कः अस्ति? अत्र तु साक्षात् प्रश्नः एव अस्ति, कः अस्ति इत्येव प्रश्नः अत्र। कः अस्ति? धर्मज्ञः, कृतज्ञः, सत्यवाक्यः, दृढव्रतः, गुणवान्, वीर्यवान्। सत्यं। कुत्र? अस्मिन् लोके। कुत्र इत्युक्ते अस्मिन् लोके। कदा? साम्प्रतं। तावदेव आकाङ्क्षा। बहु उत्तमं। भवती एव अन्वयवाक्ये अपि वदतु। अस्मिन् लोके साम्प्रतम् अस्मिन् लोके कः गुणवान्, वीर्यवान्, धर्मज्ञः, कृतज्ञः, सत्यवाक्यः, दृढव्रतः च अस्ति। बहु उत्तमं, बहु उत्तमं। तावदेव अन्वयः। अग्रे पदार्थः। सुनीता महोदय, पदार्थः प्रत्येकस्य पदस्य किञ्चित् साम्प्रतम् इत्युक्ते इदानीं, नौ, एट् दिस् टैम्, नौ, वर्तमानकाले। स्पष्टं वा? सो अस्मिन् लोके इदानीम् अस्मिन् लोके कः अर्थः कः अस्मिन् लोके इत्यस्य? अस्मिन् लोके मीन्स् in this world. सत्यम्, in this world आङ्ग्लभाषायां, किन्तु संस्कृतभाषायाम् अन्यानि कानि पदानि वक्तुं शक्नुमः? अस्मिन् लोके इति एतेन किं सूचितं? स्वर्गलोके, नरकलोके, भूलोके, कः वा अर्थः अत्र? मनुष्यलोके। आम्, मनुष्यलोके, भूलोके, मनुष्यलोके। एषः प्रश्नः, एतं प्रश्नं कः अस्ति अत्र प्रश्नः? पृथ्वी अस्मिन् लोके, लैक् पृथ्वी लोके
न न न न न कः पृच्छति एषः प्रश्नः एतं प्रश्नं कः पृच्छति आम् वाल्मीकिः न पूर्वस्मिन् श्लोके किम् ओके अभवत् वाल्मीकिः कं पृच्छति नारदमुनिः नारदमुनिं नारदमुनिं पृच्छति किं पृच्छति कः प्रश्नः अत्र अस्ति प्रश्नः ओके अस्मिन् लोके साम्प्रतं कः गुणवान् वीर्यवान् इति तर्हि अत्र अस्मिन् लोके तर्हि एषा एतत् सम्भाषणं कुत्र कुत्र अभवत् मर्त्यलोके एव मनुष्यलोके एव न तु स्वर्गलोके तर्हि अस्मिन् लोके इत्यस्य अर्थः यथा जे.के. महोदय उक्तवान् मनुष्यलोके गुणवान् इत्यस्य कः अर्थः गुणवान् मीन्स् हू इस् इंटेलिजेंट न न न न न संस्कृतभाषायामेव वदतु गुणवान् मीन्स् मीन्स् इति नास्ति शुभ गुण सः गुण अस्ति चेत् गुणवान् गुणः अस्ति चेत् गुणवान् प्रयत्नं करोतु वीर्यवान् इत्युक्ते वीर्यम् अस्ति चेत् वीर्यवान् तर्हि अन्यत् किमपि पदं चिन्तयतु बलं वीर्यं शौर्यं बलं पराक्रमं यः करोति तावत् सः वीर्यवान् धर्मज्ञः धर्मः करोति धर्मकार्यं करोति करोति इति अस्ति वा अत्र न करोति नास्ति धर्मज्ञः धर्म ज्ञानम् अस्ति धर्मस्य ज्ञानम् अस्ति धर्मं जानाति यः धर्मं जानाति तावत् अग्रे नोट् करोति जानाति ज्ञधातु क्रीधातु कृतज्ञः कृत मीन्स् नो दिस् इस् कृतज्ञता नास्ति कृतज्ञता भवति कृतज्ञता भवति यस्य मनसि अग्रे सत्यवाक्यः कृतज्ञः सत्यवाक्य वदति सत्यवाक्यं सर्वदा सत्यवाक्यम् लैक् प्रयोजनं करोति उत्तमं दृढव्रतः दृढव्रतः मीन्स् दृढप्रतिज्ञा यस्य अस्ति अस्तु दृढप्रतिज्ञा यस्य सः इति सः अस्मिन् लोके सः गुणवान् वीर्यवान् धर्मज्ञः कृतज्ञः सत्यवाक्यः दृढव्रतः अस्ति चेत् कः सः इति प्रश्नः कः सः वाल्मीकिमुनेः एषः प्रश्नः तर्हि अग्रिमं किं भावार्थः इति भवती एव उक्तवती तर्हि निदर्शनं गुरुराज महोदय व्याकरणदृष्ट्या किं किं वक्तुं शक्नुमः सन्धिविषये तु वयं चिन्तितवन्तः सन्धिविषये अन्यत् किमपि वक्तव्यं वा अत्र तु कः सन्धि आरम्भे नु अस्मिन् अत्र तत्र यण् सन्धि भवति सूत्रं चाट् विंडो मध्ये स्थापितवती महोदय तत् इको यण् अचि अस्ति तत्र इको यण् अचि सूत्रेण यण् सन्धि किं वदति सूत्रं तद् इकः अस्ति इकः शब्दस्य यण् भवति अचि परे एकः स्थाने यण् आदेशः अचि परे इति वक्तव्यम् इको यण् अचि इति सूत्रम् अत्र लघुरूपेण एव दत्तं तत् लघुरूपेण एव अहं तत्र स्थापितवती अस्तु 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 अन्यम् अस्ति अहं स्थापयामि अस्तु तर्हि इको यण् अचि अत्र एकः स्थाने यण् आदेशः अचि परे तर्हि एक इत्युक्ते किम् के वर्णाः
इकारः उकारः इति वक्तुं इकारः उकारः ऋकारः लृकारः आम् लकारः एव तत्र लृ इति नास्ति लकारः लकारः तर्हि कति वर्णाः आहत्य चत्वारि चत्वारः चत्वारः वर्णाः आदेशः यण् तत्र के वर्णाः यण् प्रत्याहारे यण् प्रत्याहारे माहेश्वरसूत्राणि कानि हयवरट् लण् उत्तमम् हयवरट् लण् हयवरट् एते सूत्रे इति सूत्रे हयवरट् चत्वारि एव तत्र केते वर्णाः ह नास्ति खलु य व ल पुनरे रकारः कुत्र गतः हयवरट् य व र ल उत्तमं य व र ल अस्तु महोदय हा विद्या महोदय अन्य वर्जन अपि अपलोडेड अस्ति वा अत्र मोर डिटेल वर्जन उत्तमं भगिनी अहं न ओपन कर्तुं शक्नोमि रिक्वेस्ट एक्सेस इति आम् अस्ति यू नीड एक्सेस तादृशमेव मम अपि आगच्छति क्षम्यताम् तर्हि भवती शेयर करोति तत्र सन्धिविषये अन्यत् किमपि विसर्गसन्धिविषये तु वयं चर्चितवन्तः तर्हि समासस्य विषये अहमेव वदामि तेन परिचयः भवतु अत्र कस्मिंश्चित् पुस्तके अत्र दत्तमस्ति तदेव अहं वदामि सर्वे एकवारं शृण्वन्तु ध्यानेन सत्यवाक्यः इति अस्ति खलु अत्र सत्यवाक्यः तस्य विग्रहवाक्यं दत्तमस्ति अत्र सत्यं वाक्यं यस्य सः सत्यवाक्यः किं किमस्ति सत्यं वाक्यं यस्य सः सत्यवाक्यः कः एतस्य अर्थः सत्यवाक्यः इति पदं कं सूचयति कस्य विशेषणं वाक्यस्य वा कः सत्यं वाक्यं यस्य सः तर्हि एतद् विशेषणं वाक्यस्य नास्ति खलु वाक्यस्य नास्ति मनुष्यस्य पुरुषस्य मनुष्यस्य कस्यचित् जनस्य इति वक्तुं शक्नुमः अत्र तु प्रश्नः अस्ति तस्मात् कारणात् कस्य इति न जानीमः कस्यचित् जनस्य विशेषणम् इति सत्यवाक्यः पदमेव दृष्ट्वा सत्यवाक्यः इत्युक्ते वाक्यं सत्यं भवतु तर्हि अत्र वाक्यस्य विषये इति नास्ति सत्यं वाक्यं यस्य सः सत्यवाक्यः स्पष्टं तर्हि अत्र पूर्वपद उत्तरपद इति चिन्तयतु पूर्वपदं किमत्र सत्य उत्तरपदं वाक्य प्राधान्यं कस्य अस्ति सत्यस्य वा वाक्यस्य वा वाक्यस्य चिन्तयतु सत्यस्य नास्ति वाक्यस्य नास्ति आम् नास्ति अनयोः भवति अन्यस्य बहुव्रीहि किमर्थं बहुव्रीः अन्यपदार्थप्रधानः अन्यपदस्य प्राधान्यं बहु उत्तमम् अन्यपदस्य प्राधान्यं तर्हि बहुव्रीहि समासः कः समासः भवन्तः तु जानन्ति बहुव्रीहिः समासः स्पष्टं वा एतत् अग्रे अस्ति दृढव्रतः तस्यापि भवन्तः कर्तुं शक्नुवन्ति गुरुराज महोदय वदतु दृढव्रतः इति चिन्तयतु वाक्यं यस्य सः दृढवाक्यः दृढव्रतः दृढं व्रतं यस्य सः दृढव्रतः बहुव्रीहि बहु उत्तमं दृढं व्रतं यस्य सः दृढव्रतः बहुव्रीहिः समासः उत्तमम् उत्तमं तर्हि अत्र धर्मज्ञः इति अस्ति तस्य किं दत्तमस्ति अत्र धर्मं जानाति इति धर्मज्ञः धर्मं जानाति इति
धर्मज्ञः इत्यस्य समासविषये किमपि उक्तं नास्ति अत्र। महोदय, द्वितीय धर्मं हा धर्मं द्वितीय सत्यं सत्यं धर्म इति धर्मं क्षम्यतां धर्मं जानाति इति धर्मज्ञः। तर्हि अत्र किं भवति अत्र जानाति इति क्रियापदम् समासस्य विषये वयं किं पठितवन्तः यत्र सुबन्तानां मेलनं भवति तत्र समासः। अत्र किं भवति धर्म इति सुबन्तपदं धर्मः तस्य द्वितीयविभक्तिरूपं धर्मं जानाति। यथा पूर्वं अस्माभिः दृष्टमस्ति अत्र सुबन्तयोः समसनं नास्ति। सुबन्तयोः समसनम् इत्युक्ते किम् अत्र सत्य सुबन्तपदं वाक्य सुबन्तपदं स्पष्टं वा तयोः समसनं मेलनं समस्तपदम्। अत्र धर्म सुबन्तपदं जानाति क्रियापदं तिङन्तपदं। तर्हि अत्र भिन्ना प्रक्रिया भवति। अत्र धर्म ज्ञा इति किञ्चित् अन्या प्रक्रिया अस्ति तस्मात् कारणात् इत्यस्य समस्तपदम् इति यद्यपि अस्माभिः उक्तमस्ति तत्र समासस्य कश्चन विशेषप्रकारः उक्तः नास्ति इति तावदेव अस्तु। इदानीं तस्य अनन्तरं चर्चां कुर्मः। तथैव एतत् स्पष्टं चेत् कृतज्ञः इत्यस्य किम् कृतं जानाति कृतं जानाति इति कृतज्ञः। यत् कृतम् अस्ति अन्यैः तत् जानाति यः। तत्र जानाति किमर्थं महोदय कृतं करोति न न न न उपकारम् अन्यैः कृतं। मम कृते यदि अन्यः जनः उपकारं करोति तस्य कृतं किम् अस्ति अतः जानाति स्मरति उपकारं स्मरति। सत्यं जानाति स्मरति न विस्मरति। मम कृते भवद्भिः किमपि कृतमस्ति यदि अहं स्मरामि चेत् अहं कृतज्ञः। यत् कृतः अस्ति कृतम् अहं जानामि इति अर्थः। कं जानाति इति कृतज्ञः। तथैव अन्यस्य स्मरति भिन्न प्रक्रिया किल महोदय। कृतं जानाति कृतज्ञः कृतं स्मरति कृतस्मृतः भवेत्। अत्र तु ज्ञः इत्यस्य सः एव अर्थः। तत् अन्यत्र अस्ति अत्र गुणवान्। गुणवान् इति इत्यत्र एकवारं वदामि इत्यतेषाम् अस्माभिः पठनं न अभवत्। तर्हि किम् अस्ति इति एकं वदामि। गुणाः अस्य सन्ति इति गुणवान्। किम् अभवत् तत्र? आमां गुणाः अस्य सन्ति गुणः अस्य अस्ति इति तस्य विषये चिन्ता मास्तु। तर्हि गुणाः अस्य सन्ति इति गुणवान्। तर्हि अत्र किं भवति कश्चन प्रत्ययः अस्ति मतुप् नाम्ना गुण तस्मात् परं मतुप् इत्यस्य विषये बहु चिन्ता मास्तु। इदानीं केवलं परिचयं भवतु इत्यस्मात् कारणात् एव एतत् सर्वं वदन् अस्मि। केवलं मतुप् नाम्ना वदतु। गुणाः अस्य सन्ति इति स्थाने गुणाः अस्मिन् सन्ति न भवति वा? यस्मिन् सन्ति गुणाः यस्मिन् सन्ति सः गुणवान्। गुणाः यस्मिन् सन्ति भवेत् किन्तु अत्र किं भवति मतुप् प्रत्ययस्य कश्चन विग्रहवाक्यमस्ति। मतुप् इति अस्मिन् इत्यपि भवति वा न भवति अहं न स्मरामि न जानामि। यस्मिन् सन्ति तद् गुणी भवितुम् अर्हति किल? प्रायः सत्यं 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 गुणी भवेत् तत्र। तर्हि अत्र किमस्ति मतुप् प्रत्ययः यत्र आगच्छति तत्र सम्बन्धः अस्ति। गुणाः अस्य सन्ति इति गुणवान्। मतुप् इति कश्चन तद्धितप्रत्ययः। तद्धित नाम्ना एकः प्रत्ययस्य प्रकारः तद्धितप्रत्ययः।
प्रत्ययस्य के प्रकाराः इति अनन्तरं सर्वम् अवलोकयितुं शक्नुमः। इदानीम् एतदेव अवगच्छन्तु। मतुप् नाम्ना कश्चन तद्धितप्रत्ययः, तस्य अत्र गुण इत्यनेन योजनेन गुण इत्यस्मात् योजनेन गुणवान् इति गुणवत् इति प्रातिपदिकं सिद्ध्यति। गुणवत् तस्य च गुणवान् इति रूपं भवति। गुणमतुप् इति मेलनेन गुणवत् इति प्रातिपदिकम्। तस्य प्रथमा विभक्ति पुल्लिङ्ग एकवचन रूपं गुणवान्, यथा भवत् भवान् भवति खलु तथैव। मतुप् इति तद्धितप्रत्ययः इत्येव स्मरन्तु। किं किं कः तद्धितप्रत्ययः, अन्ये के प्रत्ययाः, प्रत्ययप्रकाराः अनन्तरं द्रक्ष्यामः। तथैव वीर्यवान् इति एतत् स्पष्टमस्ति चेत् वीर्यवान् इत्यस्य किं भवितुम् अर्हति? वीर्यवत्। अस्य वीर्यं वीर्यं वीर्यम् अस्य अस्ति अस्य अस्ति सः वीर्यवान् इति वीर्यवान् इत्येव। तर्हि किं भवति अत्र? वीर्य मतुप् मिलित्वा वीर्यवत्। अत्रापि मतुप् इत्यत्र इत्संज्ञां भवन्तः स्मर्तुं शक्नुवन्ति खलु? हलन्त्यं हलन्त्यं हलन्त्यं। तथैव उकारस्य अपि अत्र अनुनासिकत्वम् अस्ति। उपदेशे जननासिको जननासिका। अनुनासिकत्वम् अस्ति, नो चेत् तत्र उच्चारणार्थे एव उकारः अस्ति। तर्हि किम् अवशिष्टम् अत्र? मत् एव अवशिष्टं। मत् एव अवशिष्टं। तस्य च कुत्रचित् मत् भवति, कुत्रचित् वत् भवति। तत्रापि नियमाः सन्ति। मत् इति अवशिष्टं, तस्य कुत्रचित् वत् भवति इति कदा भवति इति अनन्तरं द्रक्ष्यामः। परन्तु प्रक्रिया सामान्यतया का भवितुम् अर्हति इति एकवारम् उक्तवान् अहम्। अस्तु, तर्हि अन्ये के पदाः? अन्ये तु किमपि नास्ति क्लेशकरः। स्पष्टं वा? What type of samas is dharmagna? समासः नास्ति इति दृश्यते महोदय तत्र। किमर्थम् इत्युक्ते तत्र धर्मं जानाति इति क्रियापदं, तत्र प्रत्ययः भवति। तस्य विषये प्रक्रिया भिन्ना अस्ति। समास इति न उक्तमस्ति अत्र। समासः कदा भवति सामान्यतया? द्वे अपि पदे यदि द्वे अपि पदे समस्तपदे सुबन्तपदे स्तः चेत् भिन्ना प्रक्रिया तत्र। अस्तु, एतत् स्पष्टं वा एतावत्? अग्रिमः श्लोकः कः? भवती प्रेषितवती वा? भवत्याः प्रेषितं कुत्र गतं? There in the same page. आमामामां श्लोक 3। एतदेव वा? चारित्र्येण च को? 3. एतस्य अग्रे जेके महोदय कुर्यात्। पूर्वमपि जेके महोदय कृतवान् प्रायः पदच्छेदः। तर्हि अन्यः कोऽपि करोतु। शैलजा महोदय करोतु। अन्यः कोऽपि आगतः वा? एकनिमिषम्। आं न, स इदानीं कुत्रापि अन्य व्यस्ता अस्ति। सा उक्तवती मां सा। शैलजा महोदय। चारित्रेण चोक्को युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः। अत्र कुत्रचित् यदि पारायण अवसरे अत्र पदच्छेदं कृत्वा गातुं शक्नुमः। चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः।
अत्र विद्वान् कः समर्थश्च विद्वान् कः अष्टवर्णः कश्चैकप्रियदर्शनः उत्तमम् उत्तमं तर्हि भवती एव पदच्छेदः अपि करोतु पदच्छेदः चारित्रेण च कः युक्तः एकनिमिषं चारित्रेण च कः युक्तः सर्वभूतेषु कः हितः विद्वान् कः कः समर्थः च कः च एक प्रियदर्शनः कः च एक प्रियदर्शनः इति एकमेव पदमेव उत्तमम् उत्तमम् तर्हि अत्र कुत्र सन्धिः अभवत् को विसर्गसन्धि किमर्थं किं सूत्रम् उत्वम् अनन्तरं गुणसन्धिः सूत्राणि विसर्गसन्धिसूत्राणि अहं सम्यक्तया न कण्ठस्थीकरणं कृतवती तर्हि विद्यामहोदया उक्तवती महोदय पुनरेकवारं वदतु ससजुषोः रुः विद्यामहोदय वदतु कृपया प्रथमं ससजुषोरुः अत्र अस्ति महोदय विद्यामहोदय वदतु कृपया अश्वर्णः अस्ति तत्र अस्ति वा किमर्थं यकारः यकारः अश् मध्ये अस्ति आम् प्रथमं खर् नास्ति अतः अतोरोरप्लुतादप्लुते एव अत्र अनन्तरम् आगच्छति अश्वर्णः अस्ति अनन्तरं तर्हि उकारः आगच्छति उकारः गुणसन्धि भूत्वा ओकारः किं सूत्रम् आदेङ्गुणः उत्तमं तावदेव अनन्तरं किं भवति अत्र युक्तः सर्वभूतेषु युक्तः सर्व विसर्गस्य सकारः आदेशः कानि सूत्राणि सुनीता महोदय वदतु आदौ एव अस्ति प्रथमं सूत्रं तदनन्तरं किम् युक्तस् रैट् सो युक्तस् प्रथमसूत्रम् इदानीं प्रयोगं ससजुषोः रुः इत्यनेन सकारस्य स्थाने रेफः रुः भवति रेफः तस्य किं रकारस्य युक्तर् देन् युक्तस् कथं खर् अस्ति वा एतत् अस्ति किमर्थम् आङ्ग्लभाषा मा वदतु महोदय कृपया ककारः अस्ति रैट् ककार इस् खर् अत्र ककारः कुत्र अस्ति युक्त विसर्गः तु अत्र अस्ति खलु विसर्गात् परं किम् अस्ति विसर्गात् परं सकारः अस्ति सकारः खर् प्रत्याहारे अस्ति वा नास्ति सकारः खर् प्रत्याहारे नास्ति कथं कुत्र आगच्छति सकारः माहेश्वरसूत्रेषु कस्मिन् सूत्रे गडदस् जबगडदस् अग्रे गच्छतु जबगडदस् ख फ छ चटतौ कपय सससर् खर् मध्ये अस्ति श श सर न तु सससर् श सर तर्हि खर् मध्ये अस्ति तर्हि किं भवति खरीपरे खरवसानयोर्विसर्जनीयः खरवसानयोर्विसर्जनीयः कस्य रेफस्य तर्हि किं भवति पुनरेकवारं विसर्जनीयः आगच्छति तस्य किम् अग्रे युक्तस्
युक्तः सर्वभूतेषु न न न न न न न सकारात् आरभ्य ससजुषोः रुः इत्यनेन रेफः आम् खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य स्थाने विसर्गः विसर्गः विसर्गस्य किम् विसर्गस्य स्थाने स आगच्छति केन सूत्रेण सूत्रं विसर्जनीयस्य सः विसर्जनीयस्य सः खरिपरे खरिपरे तस्मात् कारणात् सकारः आगच्छति सकारः तर्हि आगच्छति युक्तस् इति भवति युक्तस् तदनन्तरम् अन्यत् किमपि सन्धि अन्यः कश्चन को सन्धि इति पुनः अस्ति न न न अत्र एव सकारः आगच्छति तस्मात् परं केवलं वर्णमेलनं वर्णमेलनं युक्तः सर्वभूतेषु उत्तमं तर्हि अत्र कः इत्यस्य स्थाने को यथा अस्माभिः दृष्टं ससजुषोः रुः अनन्तरं विद्वान् कः विद्वान् कः तत्र किमपि सन्धि नास्ति वर्णमेलनमेव कः समर्थः तत्रापि ससजुषोः रुः करवसानयोर्विसर्जनीयः विसर्जनीयस्य सः उत्तमं समर्थः च तत्र समर्थश्च तेन केन भवति अग्रे को वदति स्मिता महोदय वदतु एकनिमिषं स्मिता महोदय वदतु प्रथमतया ससजुषोः रुः भवति अनन्तरं खरवसानयोर्विसर्जनीयः तत्र विसर्गस्य स्थाने रेफा आगच्छति रेफा आगच्छति अनन्तरं विसर्जनीयस्य सः सकारस्य स्थाने विसर्गः आगच्छति अनन्तरं विसर्जनीयस्य स्थाने सकारः सकारस्य विसर्जनीयस्य सः विसर्गस्य स्थाने सकारः आगच्छति अनन्तरं श्चुत्वसन्धि भवति किं सूत्रं किम् स्तोः श्चुनाशुः तेन किं भवति सकार चवर्गस्य स्थाने सकार तवर्गस्य स्थाने शकार चवर्गः आगच्छति सकारस्य स्थाने शकारः तावदेव चकारस्य प्रभावेण सकारस्य स्थाने शकारः भवति उत्तमम् तथैव कश्च तत्रापि सा एव प्रक्रिया अनन्तरं च ए इत्यत्र किं भवति गुरुराज महोदय स्मरति वा अजय के महोदय वदतु क्षम्यतां सः किमपि न उक्तवान् बहु कालात् च वृद्धि भवति चै सूत्रं वृद्धिरादेच् वृद्धिरादेच् इत्यनेन किं भवति वृद्धिसंज्ञा वृद्धि इत्युक्ते किम् इत्येव उक्तं तत्र वृद्धि इत्युक्ते आत् एच् किन्तु कार्यं विहितं नास्ति तत्र संज्ञासूत्रं तत् वृद्धिरेचि वृद्धिरेचि इत्युक्ते वृद्धिः एचि एच् अनन्तरम् अस्ति चेत् वृद्धिः भवति एच् इत्यत्र के वर्णाः ए ओ ऐ औ उत्तमं तर्हि अत्र एकारः एच् प्रत्याहारस्य वर्णः तस्मात् पूर्वं कः वर्णः अत्र अकारः तर्हि किं भवति कार्यम् अकारः एकारयोः मेलनेन ऐकारः पूर्वपरयोः एकादेशः वृद्ध्यादेशः न तु पूर्वस्य एव पूर्वपरयोः स्थाने अ ए इत्यनयोः स्थाने ऐ आगच्छति तर्हि चैक इति भवति स्पष्टम् उत्तमं तर्हि एतद् भवति पदच्छेदः तर्हि आकाङ्क्षा कः कुर्यात् युवि महोदय करोतु कृपया क्रियापदं किम् अत्र प्रश्नः एव भवति तर्हि अत्र सुलभमेव क्रियापदं कः अस्ति किं किम् अस्ति अत्र प्रथमम् आकाङ्क्षा प्रथमं पदं क्रियापदं प्रश्न पृच्छामि कः
अस्ति हम्म, प्रश्नः अस्ति हम्म। अ, अत्र श्लोके साक्षात् प्रश्नाः सन्ति, तस्मात् कारणात् आकाङ्क्षा निर्माणावसरे क्लेशः भवितुमर्हति। तर्हि विग्रहवाक्यमेव वदतु साक्षात् महोदय, अन्वयं कृत्वा वदतु। अस्तु। अन्वयः कः? कः चारित्र्येण युक्तः च, कः सर्वभूतेषु हितः, कः विद्वानः, कः समर्थः च, कः एकप्रियदर्शनः। उत्तमं, तावदेव। कः चारित्र्येण युक्तः, कः सर्वभूतेषु हितः, कः विद्वान्, कः समर्थः, कः एकप्रियदर्शनः। एते पञ्चप्रश्नाः अत्र एकप्रियदर्शनः द्रक्ष्यामः। तर्हि अत्र आहत्य पञ्चप्रश्नाः। चारित्र्येण युक्तः, सर्वभूतेषु हितः, विद्वान्, समर्थः, एकप्रियदर्शनः। तर्हि अत्र श्लोके साक्षात् कः इति पदं कतिवारम् आगच्छति अत्र? पञ्चवारं। आम्, सत्यं सत्यं। तर्हि पञ्चवारं। तर्हि पदार्थः कः वदेत्? विद्यामहोदय प्रयत्नं करोतु। चारित्र्येण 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 युक्तः इति पदद्वयमिति चिन्तयित्वा वदतु अर्थः। चारित्र्यम् इत्युक्ते किम्? कैरेक्टर्। चारित्र्येण इत्युक्ते यत्र शीलः सः बहु उत्तमं, बहु उत्तमं। शीलः यस्य अस्ति, शीलसम्पन्नः, तावदेव। चारित्रम् इति अस्ति वा? नपुंसकलिङ्गं चारित्र्यं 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 त्रयं न त्र्यं त्र्यं चारित्र्यं सर्वभूतेषु हितः। नपुंसकलिङ्गं तदेव किल पद? अस्तु अस्तु, पदपरिचयः खलु? आमां, क्षम्यतां, पदपरिचयः करोतु। चारित्र्येण अत्र चारित्रः तृतीया विभक्ति महोदय। रामेण चारित्रः चारित्रेण तृतीया विभक्ति न? आमां, तर्हि चारित्रं तत्र त्र्यम् इति न वदामः। चारित्रं न महोदय, चारित्रः कः चारित्रः? चारित्रमिति चिन्तयतु। एकनिमिषं। चरित्रः चारित्र्यं भवति, चरित्रः एकनिमिषं, किञ्चित् गृहकार्यम् आगतम् अत्र। You need a soft something, napkin. क्षम्यतां, किञ्चित् गृहकार्यम्। तर्हि चारित्रम् इति नपुंसकलिङ्गपदं, तस्य तृतीया विभक्त्यन्तम् एकवचनं वा महोदय? चारित्रं वा? आम्, चारित्रं तृतीया विभक्ति अकारान्त नपुंसकलिङ्गपदम् एकवचनम्। उत्तमम्। एकवचन। अग्रे युक्तः च इति किम्? मकारान्त? न न न, मकारान्त नास्ति। फलवत् महोदय। प्रातिपदिकं फल। फलमित्यस्य प्रातिपदिकं किम्? फल। तावदेव, तथैव अकारान्तम्। अग्रे युक्तः च इति किम्? अव्ययपदं। च इति अव्ययपदं। कः इति किं मकारान्त पदं, सर्वनामशब्दः, पुल्लिङ्गपदं,
प्रथमा विभक्ति एकवचनम्। उत्तमम्। कः युक्तः, युक्तः इति प्रथमा विभक्ति अकारान्त पुल्लिङ्गपदं प्रथमा विभक्ति एकवचनं। सर्व इति पृथक् रूपेण कुर्मः वा? न एकमेव पदं खलु, समस्तपदं। समस्तपदं। सर्वभूतेषु इति सप्तमी विभक्ति, सप्तमी बहुवचनं, समस्तपदं। लिङ्गः पुल्लिङ्गपदं। तर्हि तस्य अन्ते कः अकारान्त? अकारान्त एव, सर्वभूतः। सर्वभूतः। अग्रे कः इति जानीमः? हितः। हितः, हितः अकारान्त पुल्लिङ्गपदम् एक प्रथमा विभक्ति एकवचनम्। उत्तमम् उत्तमम्। तर्हि अग्रे स्मिता महोदय उक्तवती वा? एकवारं वदतु। विद्वान्। विद्वान् तकारान्तः पुल्लिङ्गः। न सकारान्त, विद्वस्। विद्वत् न वा? न, विद्वस्। विद्वान्, विद्वांस, विद्वांसो, विद्वांसः। अस्तु। सकारान्तः पुल्लिङ्गः, विद्वस् शब्दः, प्रथमा विभक्तिः एकवचनान्तरूपं पदम्। उत्तमम्। किं सर्वनामशब्दः, मकारान्तः पुल्लिङ्गः, प्रथमा विभक्ति एकवचनान्तरूपं। समर्थः अकारान्तः पुल्लिङ्गः, समर्थ शब्दः, प्रथमा विभक्ति एकवचनान्तरूपं च अव्ययपदम्। अनन्तरम् एकप्रियदर्शनः अकारान्तः पुल्लिङ्गः, एकप्रियदर्शन शब्दः, प्रथमा विभक्ति एकवचनान्तरूपम्। उत्तमम्। तर्हि पदार्थः इति द्रक्ष्यामः। चारित्र्येण युक्तः इति अस्माभिः दृष्टमस्ति। विद्यामहोदया उक्तवती शीलः इति, शीलसम्पन्नः चारित्र्येण युक्तः। तर्हि सर्वभूतेषु हितः। सर्वभूतेषु इत्युक्ते किं? यः कोऽपि जानाति वदतु इदानीं। सर्वभूतेषु सर्वे जनाः सर्वेषु जनेषु हितः। यः भूतेषु प्राणिषु, सर्वेषु प्राणिषु वक्तुं शक्नुमः। हितः न तु केवलं जनेषु, अत्र प्राणिषु अपि। जीवेषु भवति वा? जीवेषु, आम्। सर्वेषु जीवेषु, सर्वेषु प्राणिषु, जन्तुषु, जीवजन्तुषु, जन्तुषु, याम्। जन्तुः इति प्रायः नपुंसक अथवा जीवेषु तु भवति एव। आम्। हितः इत्युक्ते किं? हितं करोति। आम्, हितं करोति, हितकरः। प्रियः भवति। न न न न, हितमिति भिन्नं, प्रियमिति भिन्नं। हितं करोति इति भिन्नं। हितमित्युक्ते किञ्चित् शुभं करोति, कल्याणं करोति, तस्य उद्धारं करोति केनचित् कारणेन। प्रियमिति न। अत्र प्रसिद्धैकम् अस्ति, सत्यं प्रियं, सत्यं वद, हितं वद, मितं वद। सत्यं वद, हितं कुरु। न, तद् भिन्नं। वचनं कथं भवतु इत्युक्ते इत्यर्थकं किमपि अस्ति, सत्यं, हितं, मितं च। अस्माभिः यत्किमपि वक्तव्यं तत् मितं भवतु, जल्पनं मा भवतु। तथैव तत् सत्यमपि भवतु, किन्तु कटुवाक्यं मा भवतु, प्रियं भवतु। सत्यं भवतु, हितमपि भवतु, मितमपि भवतु, प्रियमपि भवतु। एतत् किमपि अस्ति, प्रायः त्रयः एव सन्ति, किन्तु तत्र मितं हितं सर्वम् अस्ति। हितकरः, तेन उद्धारः भवतु इति। अग्रे विद्वान् इत्युक्ते पंडितः, पण्डितः, सत्यं, निपुणः। आम्।
पटुः पटुः शास्त्रज्ञः इति वदति अत्र अस्मिन् पुस्तके, किन्तु अत्र अस्माकं प्रायः शास्त्रज्ञः इत्युक्ते सायण्टिस्ट् इति अस्ति, तथा न। शास्त्रं जानाति, शास्त्रं जानाति सः शास्त्रज्ञः। समर्थः समर्थः निपुणः इति भिन्नः। क्षमा करोति, क्षमां करोति इति कृपालु इति प्रायः, क्षमाशीलः। समर्थः इत्युक्ते किं? केपेबल, सत्यं, बलवान्। क्षमः इति वदति, क्षमः इत्युक्ते सक्षमः, सक्षमः कर्तुं शक्नोति सः, तस्य बलम् अस्ति तावत्, यत् करणीयं सः कर्तुं शक्नोति। किं किं सक्षमः इति अहं न जानामि। समर्थः, समर्थः इत्युक्ते कर्तुं शक्नोति, बलवान् अस्ति, न केवलं वदति, कर्तुमपि शक्नोति। समर्थः, सक्षमः, बलवान्। तथैव एकप्रियदर्शनः, तस्य सर्वेषां नित्यं प्रियः इति उक्तमस्ति अत्र। सर्वप्रियः, सर्वप्रियः नित्यं, सर्वप्रिय नित्यं, सर्वेषां नित्यं प्रियः। सुन्दरम् अस्ति, दर्शने प्रियः अस्ति, तादृशं वा? तथा नास्ति, तत्र समासस्य विषये किमस्ति, प्रियं दर्शनं यस्य सः, सत्यं, किन्तु प्रियं दर्शनम् इत्युक्ते सः दर्शने एव सुन्दरः इति न, तस्य दर्शनेन आनन्दः अनुभूयते। किमर्थम्? अस्माकं मनसि प्रीतिः अस्ति तस्य विषये। सत्यं, गुरु भवतु, कोऽपि भवतु, अहं कमपि दृष्ट्वा यदि अस्माकं मनसि आनन्दः अनुभूयते तर्हि प्रियदर्शनः। न तु केवलं किं भवतु तस्य विषये स्तुतिः इत्येव इति न, आनन्दः अपि भवतु मनसि। तर्हि एकं प्रियं दर्शनं यस्य सः इति बहुव्रीहिः अस्ति, तत् द्रक्ष्यामः। तर्हि पदानाम् अर्थः स्पष्टं वा? एकप्रिय, एकं किं वदति महोदय? केवलम् इति, तादृशः प्रियदर्शनः अन्यः नास्ति कोऽपि। अस्तु, उच्चतरः, सर्वेषां मनसि एव प्रियं जनयति, न तु सर्वेषां मनसि एव, सर्वेषां मनसि यादृश आनन्दः यस्य दर्शनेन अनुभूयते तादृशः कस्यचित् अन्यस्य दर्शनेन न इति। one and only kind. One and only, सत्यं, one and only, तावदेव। तर्हि पदानाम् अर्थः स्पष्टः अस्ति चेत् भावार्थः अपि स्पष्टः। व्याकरणविषये अस्माभिः सन्धिः अपि दृष्टः। समासः अत्र किमस्ति इत्युक्ते, सर्वभूतेषु, सर्वभूतेषु अत्र किं भवति? अत्र विग्रहवाक्यं साक्षात् लिखामि, यतोहि समासः अस्माभिः न पठितः। सर्वाणि च तानि भूतानि इति दत्तमस्ति। सर्वाणि च तानि भूतानि, सर्वभूतानि। तर्हि सर्वभूतानि कानि? सर्वाणि च तानि भूतानि। तस्य सप्तमी भक्ति किं? तेषु किं भवति? सर्वभूतेषु। यदि पदं प्रथमा विभक्त्यां नास्ति चेत् अस्माभिः विग्रहवाक्ये किं भवति? आरम्भे तस्य प्रथमा विभक्तिरूपं चिन्तयित्वा तस्य विग्रहवाक्यं, तदनन्तरं या कापि विभक्तिः अस्ति तां चिन्तयित्वा तत्र तादृशं सर्वनामं योजयित्वा वक्तुं शक्नुमः।
सर्वभूतानि इति प्रथमाविभक्त्यन्तं रूपं खलु सर्वभूतेषु इत्यस्य। तर्हि सर्वाणि च तानि भूतानि सर्वभूतानि तेषु सर्वभूतेषु इति प्रक्रिया अस्ति। So it is dvandva, right? न न न अत्र के प्रकाराः समासस्य पुनरेकवारं वदतु। उत्तरपदप्रधानः उत्तरपदार्थप्रधानः कः? तत्पुरुष तत्पुरुष तथैव अन्यपदार्थप्रधानः बहुव्रीहि उभयपदार्थप्रधानः द्वन्द्वः द्वन्द्व तर्हि अवशिष्टः कः? अव्ययी पूर्वपदार्थप्रधानः। पूर्वपदार्थ अव्ययी भावः। अव्ययीभावः। अस्तु अव्ययीभावः पूर्वपदार्थप्रधानः अव्ययीभावः। तस्य च एकः एकनिमिषं तत्र महोदय सर्व इति सर्वनामपदं सर्वाणि तानि भूतानि सर्व समस्तपदं कथं प्रातिपदिकं सर्वं तादृशम् अस्ति चेत् कथम् अव्ययं भवति? सर्वं सर्वाणि सर्वः सर्वे न अव्ययपदं न सर्वनामपदं नामपदम् अनन्तरं अस्तु भूतेषु सर्वाणि भूतानि राइट सो द्वन्द्व सर्वभूतानि आमामां द्वन्द्व नास्ति। अत्र प्राधान्यं कस्य अस्ति? सर्वाणि इत्यस्य वा भूतानि इत्यस्य? भूतानि भूते तर्हि उत्तरपदार्थप्रधानः खलु तत्पुरुषः तत्पुरुषे एव तस्य च तस्य एक अन्य प्रकारः अस्ति कर्मधारय इति। कर्मधारय तत्पुरुषः कर्मधारय समासः इति तत्पुरुषस्य एव एकः प्रकारः। ओके कर्मधारय इति तत्पुरुषस्य एव एकः प्रकारः इत्येव स्मरतु इदानीं। कर्मधारय तत्पुरुषः इति चिन्तयितुं शक्नुमः। स्पष्टम्? तर्हि सर्वभूतेषु इति कर्मधारयः समासः। अनन्तरम् एकप्रियदर्शनः अत्र एतस्य किं भवति? एकं प्रियं दर्शनं यस्य सः एकप्रियदर्शनः। अत्र अन्यत् किमपि कर्तुम् आवश्यकं नास्ति तेषु इति किमपि। किमर्थं? श्लोके साक्षात् प्रथमाविभक्त्यन्तम् एव रूपमस्ति। एकं प्रियं दर्शनं यस्य सः एकप्रियदर्शनः। तर्हि कस्य प्राधान्यम् अत्र? एकस्य वा प्रियस्य वा दर्शनस्य? अन्यपदार्थप्रधानः। तर्हि कः समासः? बहुव्रीहिः। तावदेव उत्तमम्। अनन्तरं किमस्ति? विद्वान् इति वयं जानीमः। तत्तु तथैव समर्थः इत्यपि अस्ति। तस्य किञ्चित् विशेष किमपि नास्ति अत्र। तावदेव। स्पष्टम्? एतत् स्पष्टमस्ति चेत् तृतीयः श्लोकः अपि एकवारं झटिति द्रक्ष्यामः। अग्रे सरेम। श्लोकत्रयमत्र एकस्मिन् एव समूहे। चतुर्थश्लोकः। तर्हि अस्य पाठस्य तृतीयश्लोकः। किम् अभवत् अत्र? नास्ति अत्र? अस्ति रिफ्रेश्। नो इट इज देयर अत्र अस्ति। सत्यं क्षम्यताम्। अग्रे कः पठति अत्र? केन? गुरुराज महोदय वदति वा? पदच्छेदः वदतु। प्रथमं श्लोकं पठामः महोदय। तावत् उत्तमं। श्लोकं पठतु गुरुराज महोदय। आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः तस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। उत्तमं। तर्हि अत्र जितक्रोधो पदस्य अन्ते अस्ति इत्यस्मात् कारणात् क्रोधः इति वक्तव्यम्। पुनरेकवारं पठतु। आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः
कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। तथैव पदस्य अन्ते विसर्गः अस्ति खलु, तस्मात् कारणात् तस्य उच्चारणं पूर्णं भवतु। पुनरेकवारं पठतु। कस्य शब्दस्य महोदय? क्रोधः इत्यत्र क्रोध इति वक्तव्यं नास्ति, क्रोधः इति पूर्णं वक्तव्यम्। आत्मवान् कोजितः क्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। उत्तमं। पदच्छेदः करोतु। आत्मवान् कः जितक्रोधः द्युतिमान् कः अनसूयकः कस्य बिभ्यति देवाः च जातरोषस्य समस्तपदमस्ति वा? जातरोषस्य संयुगे। तावदेव। सन्धिः कुत्र कुत्र कः इति अस्माभिः दृष्टमस्ति। जितक्रोधः द्युतिमान्, अत्रापि विसर्गस्य स्थाने ओकारः पूर्वं दृष्टमस्ति अस्माभिः। अन्यः देवाश्च, अत्रापि विसर्गसन्धिः श्रुत्वम्, अन्यत् किमपि नास्ति सन्धि। तर्हि अत्र पदच्छेदः भवति। तदनन्तरम् आकाङ्क्षा किं का भवितुमर्हति? पदपरिचयः कुर्मः तस्मात् पूर्वम्। आत्मवान् इत्युक्ते किम्? आत्मवान् तस्य आत्मवत् शब्दस्य तकारान्त पुल्लिङ्ग प्रथमा अर्थ वदतु एकवारम्। अर्थः न क्षम्यतां, यथा भवान् वदति पदपरिचयः करोतु आरम्भे। आत्मवान् कीदृशं पदम्? आत्मवान् आत्मवत् पदस्य आत्मवत् पदं तकारान्त पुल्लिङ्गपदं प्रथमा विभक्ति एकवचनम्। उत्तमं। प्रथमा विभक्ति किमर्थं द्वितीया? जितक्रोधः अकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्ति एकवचन। तत्र समस्तपदः अस्ति विमन्ये। उत्तमं। द्युतिमान् आत्मवान् वत् द्युतिमत् शब्दस्य तकारान्त पुल्लिङ्ग शब्दस्य प्रथमा विभक्ति एकवचनम्। अनसूयकः कः किं शब्दस्य प्रथमा विभक्ति एकवचनं सर्वनामपदं। तत्र जितक्रोध अनसूयकः अपि पुल्लिङ्गशब्द अकारान्त पुल्लिङ्गशब्द प्रथमा विभक्ति एकवचन अनसूयकः तत्र समस्तपदम् अस्ति। तस्य किं शब्दस्य मकारान्त सर्वनामपदस्य षष्ठीविभक्ति पुल्लिङ्गशब्द षष्ठीविभक्ति एकवचनान्तं पदम्। उत्तमं। बिभ्यति तत्र लट् लकार प्रथमा पुरुष एकवचन धातुः। बिभ्यति भी धातु वा? भी धातु। अत्र वचनं बहुवचनमस्ति। बिभेति इति एकवचनमस्ति। आमां देवाः बिभ्यति। देवाः इत्यस्य किम्? देवः पदस्य पुल्लिङ्ग पदस्य बहुवचनं प्रथमा विभक्ति बहुवचनं। जातरोषः अकारान्त पुल्लिङ्ग तस्य षष्ठी विभक्ति एकवचनान्तपदम्। उत्तमं। संयुगे तत्र सप्तमी विभक्ति संयुगः शब्दस्य पुल्लिङ्ग शब्दस्य सप्तमी विभक्ति एकवचन समस्तपदं युग संयुग। उत्तमं। तर्हि आकाङ्क्षा इत्यस्य चिन्तनम् आवश्यकं नास्ति। पदार्थः दृष्ट्वा अन्वयवाक्यं किमिति द्रक्ष्यामः समयस्य अभावात्। आत्मवान् इत्युक्ते किम्? आत्मेन रमति। आत्मवान् न सत्यं तथा वक्तुं शक्नुमः। आत्मनि एव रमते यः। स्वाधीन अन्तःकरणः इति दत्तमस्ति अत्र। स्वाधीन अन्तःकरणः इत्युक्ते स्वस्य आत्मनः सः एव स्वामी।
स्वस्य आत्मनः सह एव स्वामी इति चिन्तयतु। जितक्रोधः अन्तःकरणः स्वाधीनः अन्तःकरणः यस्य यस्य अन्तःकरणः स्वाधीनः अस्ति, स्वस्य अधीनः अस्ति। आम्, अन्यत् किमपि आवश्यकं नास्ति। अस्माकं किं भवति अन्तःकरणे? अस्माकम् अन्तःकरणस्य रिमोट् कण्ट्रोल् कुत्र अस्ति? वयम् अन्तःकरणे एव नास्ति महोदय, सर्वदा वयं सर्वेषां हस्ते अस्ति, सर्वेषां हस्ते अस्ति अस्माकम् अन्तःकरणस्य रिमोट् कण्ट्रोल् खलु। कोऽपि आगत्य किञ्चित् किमपि कर्तुं शक्नोति। जितक्रोधः इत्युक्ते जितक्रोधः यः सः क्रोधस्य विजयं प्राप्नोति। आम्, प्राप्तवान्। द्युतिमान् द्युतिः इत्युक्ते किं? द्युतिः इत्युक्ते शैन्। सत्यं। तस्य कान्तिसम्पन्नः इति उक्तमस्ति। कान्तिः इत्युक्ते कान्तिसम्पन्नः। अनसूयकः सत्यम्, असूयारहितः। असूयारहितः, असूया नास्ति। संयुगे इत्युक्ते क्षम्यताम्, अग्रे किं? कस्य? बिभ्यति जानीमः, देवाः जानीमः एव। देवाः इत्युक्ते अन्यत् पदं किं वक्तुं शक्नुमः? देवाः अमराः इति दत्तमस्ति अत्र। द्योः सुराः सत्यम्, उत्तमम्। जातरोषस्य रोषः इत्युक्ते क्रोधः। तस्य विजयी प्राप्तवान्। तत्र न अत्र जितक्रोधः इति नास्ति। यस्य क्रोधः जातः अस्ति सः, यदा तस्य क्रोधः जायते तदा किं भवति? बिभ्यति, देवाः अपि बिभ्यति। यद्यपि सः जितक्रोधः, कस्मिंश्चित् समये यदि सः स्वयमेव चिन्तयित्वा क्रोधं जनयित्वा किमपि करोति चेत् किं भवति? देवाः अपि बिभ्यति। समुद्रराजः अपि बिभ्यति। सत्यं। कुत्र? संयुगे। संयुगे इत्युक्ते किं? युद्धे। आम्, समरे, युद्धक्षेत्रे। संयुगः इत्युक्ते युद्धक्षेत्रः, समरः। समरः इति अन्यत् पदं। समरः, समरः, संयुगे। अष्टम। तर्हि अन्वयवाक्यं किं भवतु? भवेत् अत्रापि प्रश्नाः एव सन्ति। तर्हि बहूनि वाक्यानि। कः आत्मवान्, कः जितक्रोधः, कः अनसूयकः, जातरोषस्य, कस्य जातरोषस्य संयुगे बिभ्यति देवाः, कस्य जातरोषस्य देवाः बिभ्यति च। देवाः अपि संयुगे। संयुगे। तर्हि अत्र कस्य किमर्थं दत्तमस्ति? कस्मात् भवेत् अत्र, किन्तु षष्ठी दत्तमस्ति। बिभ्यति इत्यत्र प्रायः पञ्चमी भवति खलु? पञ्चमी। तर्हि अत्र षष्ठी दत्तमस्ति। कस्य देवाः, कस्मात् जातरोषात् देवाः बिभ्यति इति प्रायः भिन्नं भवितुमर्हति, किन्तु अत्र षष्ठी अपि दत्तमस्ति। आर्षप्रयोगः अस्ति वा तावदपि वक्तुं शक्नुमः इति। कस्य जातरोषस्य? सत्यं, कस्य जातरोषस्य इति तु सत्यं, किन्तु तेन किं? देवाः बिभ्यति खलु। तर्हि कस्मात् पञ्चमीः इति प्रायः अस्माभिः पठितमस्ति, किन्तु सर्वत्र तथैव इति नास्ति। उपपदविभक्तयः अपि भवितुम् अर्हन्ति। तर्हि अर्थः तु तावदेव, कस्मात् जातरोषात् देवाः अपि बिभ्यति। तर्हि अर्थः स्पष्टः वा? तर्हि तथैव अत्र शब्दस्य विषये किञ्चित् वक्तव्यम् इत्युक्ते जितक्रोधः, तत्र समासः किं भवितुमर्हति? जितः क्रोधः येन सह।
ओके जितः पूर्व क्रो हाँ? जितः क्रोधः जितः इति कीदृशं रूपं तप्रत्ययान्त यथा गतः पठितः तावत् येन सह जितः अव्ययी क्रोधः अव्ययी भावरे न न न न न प्राधान्यं कस्य अस्ति पूर्वपदार्थ प्रधानः जितस्य वा क्रोधस्य वा क्रोधस्य न हा? जितस्य नास्ति बहुव्रीहि अस्ति बहुव्रीहि अन्य जितस्यपि नास्ति क्रोधस्यपि नास्ति अन्येन हा अन्यपदार्थप्रधानः यः बहुव्रीहिः तथैव जातरोषस्य जातः रोषः यस्य सः जातरोषः तस्य जातरोषस्य बहुव्रीहि जातः रोषः जातः रोषः यस्य सः सः जाति जातरोषः तस्य जातरोषस्य इति कर्तव्यं स्पष्टं वा तर्हि कः समासः अत्र बहुव्रीहिः बहुव्रीहिः इत्येव अनसूयकः अत्र किं भवति सूयकः इति जानीमः न असूयकः न असूयकः सः नेगेशन् एव अत्र नै समासः न असूयकः अत्र आरम्भे अकारः अस्ति तस्मात् कारणात् न भवति अन् भवति अन् अधिक अन् योगः असूयकः अन् असूयकः किं भवति मिलित्वा अनसूयकः तावदेव तर्हि अत्र नै समासः आम् एतस्य समासस्य एतदपि तत्पुरुषस्य प्रकारः यथा कर्मधारया अहं पूर्वम् उक्तवान् तथैव अत्रापि प्राधान्यं कस्य अस्ति अत्रापि नै तत्पुरुष इत्येव कुत्र अस्ति महोदय वयं पठितवन्तः वा नै न न न तत्पुरुषस्य एकः प्रकारः इत्येव स्मरतु अवगच्छतु नै तत्पुरुष उत्तरपदस्य ओ तर्हि अनसूयकः अनन्तरं किमस्ति द्युतिमान् इत्युक्ते किम् आत्मवान् वयं दृष्टवन्तः वा न मतु प्रत्ययः यथा पूर्वं दृष्टवन्तः अहं गुणवान् वीर्यवान् तावदेव आत्मवान् गुणवान् वीर्यवान् तथैव आत्मवान् आत्मा अस्य अस्ति इति आत्मवान् आत्मवत् आत्मवान् तथैव द्युतिमान् अत्र मत् आगच्छति न तु वत् अत्रैव पश्यन्तु द्युतिमान् इत्यत्र म अस्ति किन्तु आत्मवान् इत्यत्र व अस्ति कुत्रचित् मतु प्रत्ययस्य मत् इत्यस्य स्थाने वत् अत्र साक्षात् मत् एव द्युतिः अस्य अस्ति इति द्युतिमान् द्युतिमत् इति प्रातिपदिकम् स्पष्टम् तर्हि अत्र स्थगयामः समयः अपि जातः अस्ति वा कश्चन प्रश्नः समापनात् पूर्वं समासस्य विषये किञ्चित् क्लेशः अनुभवामि कथं निर्णयं कुर्मः इति आमां सः एव तदेव मम प्रयोजनमस्ति महोदय क्लेशः भवति इति नास्ति प्रयोजनं किन्तु शनैः परिचयं कृत्वा अनन्तरं सर्वमेकवारं द्रक्ष्यामः इत्येव समासस्य दीर्घविषयः तर्हि कीदृशाः समासाः के प्रकाराः इत्यस्य स्थूलतया परिचयं भवतु इति मम प्रयोजनं महोदय युबि महोदय वदतु किमपि उक्तवान् वा महोदय अस्तु तर्हि अत्र स्थगयामः तर्हि विद्यामहोदय प्रार्थनां करोतु अन्तिमम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः
हरि ओम नमः सर्वेभ्यः धन्यवादाः पुनर्मिलामः धन्यवादः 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 महोदय।